नमो नमः सर्वेभ्यः। प्रियछात्राः, अद्य वयं संस्कृतमौखिककक्षायां मम परिचयः इति विषयम् अधिकृत्य वाक्यानि पठामः। My introduction in Sanskrit. मम परिचयः। अहं बालकः अस्मि। अहं बालिका अस्मि। अहं छात्रः अस्मि। अहं छात्रा अस्मि। मम नाम सागरः अस्ति। मम नाम राधा अस्ति. Children, in place of Radha and Sagar, you can put your own name. अहं नववर्षीयः बालकः अस्मि. अहं नववर्षीया बालिका अस्मि. मम जन्मदिवसः जून मासे 17 दिनाङ्के अस्ति. अहं चतुर्थ्यां कक्षायां पठामि. मह्यं संस्कृतं बहु रोचते. अहं मुम्बईनगरे वसामि. यू कैन इवन से अहं नागपुरनगरे वसामि. मम गृहे 4 जनाः सन्ति. मम मातुः नाम राधा अस्ति. मम पितुः नाम विवेकः अस्ति. मम प्रियमित्रं विवानः अस्ति. मम प्रियसखी मान्या अस्ति. Children, in place of these other names, you can put your own names. मम प्रियवर्णः रक्तः अस्ति. मम प्रियवर्णः पीतः अस्ति, हरितः अस्ति, नीलः अस्ति. Last year, children, we have learnt names or names of all varna, all colors in Sanskrit. अहं वैज्ञानिकः भवितुम् इच्छामि. अहं वैज्ञानिकी भवितुम् इच्छामि. अहं शिक्षिका और शिक्षकः, अभियंता और अभियंत्री, अहं नेता और नेत्री, अहं लेखकः और लेखिका भवितुम् इच्छामि. एषः मम परिचयः अस्ति. Children, so let us practice this sentence and get ready to introduce yourself in Sanskrit next time. Thank you.